कंट्रोल टिके दक्षिण द्वार पश्चिम द्वार कहतु माँ पाखे जिते पर्यंत आपण को आदेश न मिली एसडी साहब कि कंट्रोल रूम रू से पर्यंत आप छाड़ी आज्ञा जय जगन्नाथ। हरि हरि बोल, हरि बोला, हरि हरि बोला, हरि हरि बोला। हरि बोला, हरि हरि बोला, हरि हरि बोला। अतः पंचदश अध्याय श्री भगवान उवाच ऋतमूलमर्धशाखामस्य तत्रारुराव्ययम् छन्दांसि यस्य पर्णानि जस्तभेद सवेदवित् अदुर्चादुपसुता तस्य शाखा गुणा प्रवृदा विषया प्रवाणा अधश्च मूलानि निसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमसह्य तथोपलभ्यते नातन चार्दिन च सम्प्रतिष्ठा अस्य ततमेन सुविरूढमूलमसङ्गशस्त्रेण दृढेन चित्वा तत्पदः तत्परिमार्गितव्यम् यस्मिन् गता न निवर्तन्ते भूयः तमेव चाद्य पुरुषः प्रपद्ये यथा प्रभृति वसुता पुराणी निर्माणमोहजितसङ्गदोषाध्यत्वम् इत्याविनिरोधकामः द्वन्द्वे विमुक्ते सुखदुःखसङ्गे गच्छन्त गूढापदमं तत् न तत् भासयते सूर्य न शशाङ्क न पावक यत् गत्वा न निवर्तन्ते तद्धामं परमं मम त्वमेवांसि जीवलोके जीवभूत सनातन मनसष्टानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं च वाप्नोति यच्छा विक्रमातीश्वर गृहीतैतानि संजान्ति वायुर्गन्धानि वासयात् श्रोतं चक्षुप्रसनं च रसनं घ्राणमेव च यदादित्यं गतं तेजं जगत् भासयतेऽखिलम् छिद्रमसि यदाग्नो तद्दाजो विद्धि मामकाम् समाविश्य च भूतानि धारयाम्यामोजसा पुष्पकानि हरि बोला, हरि हरि बोला, हरि हरि बोला। परमात्मा गिराहृतम् लोकत्रयमाविश्यं विवर्ताय ईश्वर यस्मादक्षरमतोऽपि चरदापि चोत्तमः अतस्मै लोके च वेदे स प्रथितः पुरुषोत्तमः मामेव सम्मूढो जानाति पुरुषोत्तमः सर्वं विभजन्ति मां सर्वभावेन भारत इति वैहतमं शास्त्रमिदमुक्तं मया नघ